अस्मच्छ्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविधुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। अद्य अस्माकं चिन्तनविषयः काललक्षणं। जन्यानां जनकः कालः, जगताम् आश्रयो मतः, परापरत्वधीहेतुः, क्षणादिः स्याद् उपाधितः इति कारिका। कालं निरूपयति जन्यानाम् इति। जन्यानां जनकः कालः इति कालं निरूपयति। जन्यानां जनकः कालः। तत्र प्रमाणं दर्शयितुम् आह। जन्यानां जनकः कालः इति उक्तं खलु। तत्र प्रमाणं किं दर्शयितुम् आह? जगताम् इति। जगताम् आश्रयः मतः। जगताम् आश्रयः। तथा हि इदानीं घटः इत्यादि प्रतीतिः सूर्यपरिस्पन्दादिकं यदि विषयीकरोति तदा सूर्यपरिस्पन्दादिना घटादेः सम्बन्धः वाच्यः। एतावत्पर्यन्तम् इदानीं पश्यामः। कार्यसामान्यं प्रति कारणं साधारणं कारणं भवति खलु। जन्यपदार्थानां जनकः कालः इत्युक्तः। कालिकपरत्वापरत्वबुद्धिहेतुः कालः इत्यपि उक्तः। इदानीं घटः, तदानीं घटाभावः, प्रातः घटः, सायं घटो नास्ति, घटाभावः इत्यादि प्रतीतयः तु जगति वर्तन्ते एव। ये सर्वे प्रतीतयः कथं भवति इत्युक्ते सूर्यपरिस्पन्दादिकं तदाधारीकृत्य एव ये सर्वे वक्तुं शक्यन्ते। स सम्बन्धः संयोगः वा इत्युक्ते न भवति। अतः संयोगादि स च सम्बन्धः संयोगादिर्न सम्भवति इति काले एव तत्सम्बन्धघटः कल्प्यते। कालः इति कालिकसम्बन्धः अस्माभिः उच्यते खलु। किमर्थं कालिकसम्बन्धः आवश्यकम् इत्युक्ते यदि सूर्यपरिस्पन्दादिकं स्वीकृत्य अस्माभिः उच्यते खलु। इदानीं गृहं, तदानीं गृहाभावः, ह्यस्तन उत्सवः, अद्य उत्सवाभावः, किमपि वदामः तस्य वर्तते न वर्तते इति। यदि कालः एकः एव इति वदामः चेत् किं भवति? अद्य उत्सवः अद्य वर्तते खलु। अद्य सायं यदि उत्सवः नास्ति चेत् अद्य उत्सवः नास्ति इत्येव वक्तव्यं भवति खलु। तदा अद्य उत्सवः स्वीकुर्मः वा अद्य उत्सवः नास्ति इति स्वीकुर्मः वा? यदि कालः नास्ति चेत् तत्र अस्माकं बाधा भवति। द्वयमपि विरुद्धवाक्यं खलु। उत्सवः अद्य उत्सवः नास्ति। इदानीं घटः, तदानीं घटाभावः, सायं घटाभावः, प्रातः घटः। एवं वदामः चेत् तत्र प्रातः सायमिति समयः अपेक्षते खलु वक्तुम्। अतः सूर्यपरिस्पन्दादिकं स्वीकृत्य एतत् सर्वमपि तत्र उच्यते। यदि तत्र संयोगः भवति वा इत्युक्ते तत्र संयोगादिसम्बन्धः सूर्यस्य घटस्य, सूर्यस्य उत्सवस्य, सूर्यस्य मनुष्यस्य, सूर्यस्य गृहस्य च कः सम्बन्धः? संयोगसम्बन्धः वर्तते वा इत्युक्ते नास्ति। या समवायसम्बन्धः तेषु मध्ये वर्तते, तयोर्मध्ये वर्तते वा इति चेत् नास्ति। अतः सूर्यक्रिया घटयोर्मध्ये सम्बन्धः किं भवति? स्वाश्रयतपनसंयोगः इत्युच्यते। स्व इत्युक्ते सूर्यक्रिया भवति, स्वाश्रयः तपनः सूर्यः भवति, संयोगी कालः भवति, संयोगः घटेन सह तत्र परम्परासम्बन्धः इति स्वीकर्तुं शक्यते। अत्र कालसिद्ध्यर्थं ग्रन्थकारेण प्रमाणद्वयम् अस्माभिः प्रदर्शितमस्ति। प्रमाणद्वयं जन्यानां जनकः कालः, जगतामाश्रयो मतः इति एकः, परापरत्वधीहेतुः, क्षणादिः स्यात् उपाधितः इति द्वितीयः। यदि कालसिद्ध्यर्थं प्रमाणद्वयम् इत्युक्ते साधारणकारणेषु केवलं कालः एव अस्ति वा साधारणकारणं वर्तते चेत्
तत्र 9 अन्यकारणानि अपि वर्तन्ते, 8 अन्यकारणान्यपि वर्तन्ते एव खलु। अतः कार्यत्वावच्छिन्न कालिकसम्बन्धावच्छिन्न कार्यता निरूपित तादात्म्यसम्बन्धावच्छिन्न कारणता इति यदा वक्तुं शक्यते चेत् तत् कालः एव भवति, नान्यः भवति, कालः एव तत्र वर्तते। तथा लक्षणप्रमाणाभ्यां वस्तुसिद्धिः इत्युच्यते खलु। जगताम् आश्रयः इत्युक्ते आश्रयत्वेन अत्र प्रतीयते। इदानीं घटः इत्युक्ते एतत् काले एतद् वादने एतादि विषयाः अस्माभिः सर्वदा उच्चारिताः एव भवन्ति, एवमेव श्रुताः अपि भवन्ति, अनुगतविषयाः भवन्ति। इदानीं ह्यः स्वः एतद्वादने तद्वादने एतत् सर्वमपि अनुगतविषयः। कालेन सह तत्र सम्बन्ध अवगाहिता वर्तते। स च कालम् अस्वीकृत्य, यदि कालं नास्ति चेत् कालम् अस्वीकृत्य स सम्भवति वा इत्युक्ते न भवति। कालः एव पदार्थः इति अस्माकं नास्ति इति चिन्तयामः। इदानीं तदानीं कदानीं कुत्र एतत् सर्वमपि वक्तुं शक्यते वा इत्युक्ते न वक्तुं शक्यते। इदानीं घटः भूतले इति वदामः इति प्रतीतिः, कालः विषयः वा न वा। यदि तदनन्तरं नासोत्तरं न तदानीम् इति उच्यते चेत् काले भेदः नास्ति इति चिन्तयामः। कालः एकः एव खलु। यदि कालः एकः, तस्य घटेन सह सम्बन्धता वर्तते चेत् कालघटयोः सम्बन्धः नास्ति इति वक्तुं शक्यते वा। काले तु घटः वर्तते, काले घटः वर्तते, काले घटः नश्यति च। तदा कथं वक्तुं शक्यते काले घटः, काले घटः घटाभावः इति द्वयमपि वक्तुं न शक्यते खलु। यतः परस्परविरोधः तत्र वर्तते, विरुद्धः भवति। अतः इदानीं तदानीम् इत्यादिषु कालः न सम्बन्धः इत्येव अस्माभिः वक्तव्यं। किमर्थम् इत्युक्ते प्रतिक्षणं विद्यमाना काचित् क्रिया तत्र अपेक्षिता भवति अस्माकं वक्तुं। यदि सायम् इति वदामः, प्रातः इति वदामः, इदानीम् इति वदामः, मध्याह्ने इति वदामः, तदर्थं काचित् क्रिया तत्र अस्माभिः अपेक्षिता भवति। सा क्रिया किं भवति इत्युक्ते सैव सूर्यक्रियाविशेषः भवति। इदानीं तदानीम् इत्यादौ सः सूर्यक्रिया एव विषयः वर्तते। तदेव उक्तम्। इदानीं घटः इत्यादि प्रतीतिः सूर्यपरिस्पन्दादिकं यदि विषयीकरोति तदा सूर्यपरिस्पन्दादिना घटयोः सम्बन्धः वाच्यः, स च संयोगादिः न सम्भवति। कालः एव तत्सम्बन्धः घटकः कल्प्यते इति। इत्थं च तस्य आश्रयत्वमपि सम्यक् इति उच्यते। प्रथमवाक्यस्य वर्तते। तदा यदि प्रातः घटः, तदनन्तरं घटः नश्यति, सायं घटः न चेत् इदानीं घटः तदानीं घटो न इति वक्तुं शक्यते। कालः एव नास्ति चेत् वक्तुं शक्यते वा। इदानीं तदानीं सायं प्रातः एतत् सर्वे अपि सूर्यपरिस्पन्दं स्पन्दादिकम् आधारीकृत्य एव वक्तुं शक्यते अस्माभिः। तदा अस्माकं सन्देहः भवति, सूर्यक्रिया तु सूर्ये वर्तते, तस्य घटेन सह किञ्चित् सम्बन्धः वर्तते वा सूर्यक्रियायाः, न वर्तते खलु। अतः साक्षात् सम्बन्धः तत्र नास्ति इत्येव वक्तव्यं। किन्तु परम्परासम्बन्धः इति वक्तुं शक्यते। कथम् इत्युक्ते स्वाश्रय तपनसंयुक्त द्रव्यसंयुक्तत्वम् इति वक्तुं शक्यते। स्वाश्रयः स्वं सूर्यक्रिया भवति, स्वाश्रयः तपनः सूर्यः भवति, तत्संयुक्तं द्रव्यं भवति, तत्संयोगः अत्रत्य विषयैः सह तत्र सम्बन्धः वर्तते। अतः विषयैः सूर्येण च सम्बद्धः एकं द्रव्यम् अपेक्षितम्। सूर्यः अपि वर्तते, विषयः अपि वर्तते, तेषां सम्बद्धः एकं वक्तव्यं चेत् तत्र एकं द्रव्यम् अपेक्षते। सर्वत्र विद्यमानं द्रव्यं तत्तु सर्वत्र विद्यमानं भवेत्, तदेव वक्तुं शक्यते। अत्र वर्तते कुत्रचित् नास्ति इति वदामः चेत् तत्र इदानीं तदानीं तत्र यत्र एतत् सर्वमपि वक्तुं न शक्यते। अतः सर्वत्र विद्यमानं द्रव्यं वर्तेत। किं तद् द्रव्यम् इत्युक्ते सर्वत्र वर्तमानं सर्वदा वर्तमानं द्रव्यम् इत्युक्ते आकाशः। आकाशमस्ति खलु, स्वीकर्तुं शक्यते खलु इत्युक्ते आकाशः अस्त्येव, स्वीकर्तुमपि शक्यते एव। किन्तु आत्मनः दिशि एतत् सर्वे अपि केचित् वदन्ति न अहम् आत्मा न स्वीकरोमि,
अन्यत् वद न न न अहं दिक् स्वीकुर्मि काल आत्मदिक् यत् सर्वमपि वर्तते खलु अतः किं स्वीकरणीयम् एतेषां मध्ये इत्युक्ते सर्वमपि सर्वत्र सर्वदा वर्तते एव खलु इत्युक्ते तत्र विरहात् यतः अनुगतता तत्र भवति न एवम् एकः आत्मानं स्वीकरोति एकः दिक् स्वीकरोति एकः आकाशं स्वीकरोति इत्युक्ते तत्र विनिगमनाविरहः स्यात् अतः अतिरिक्तं द्रव्यम् इति रूपेण कालं स्वीकुर्मः तदेव कालस्य सिद्धिः भवति एवं कालः सिद्ध्यति यदि चतुर्णां मध्येपि तदा पूर्वपक्षः वदति भवतु इदानीम् आकाशः अस्ति आत्मा अस्ति दिक् अस्ति अतः कालः अपि अस्ति खलु चतुर्णां मध्ये विनिगमनाविरहः नास्ति वा इति प्रष्टुं शक्यते तत्रापि एवं प्रष्टुं शक्यते एव तत्र न इति वक्तुं न शक्यते किन्तु तत्र किं भवति इति चेत् तदा विनिगमनाविरहः क्लुप्तेष्वेव भवति विनिगमनाविरहात् सिद्धं यदि एकः भवति चेत् पुनः तत्र विनिगमनाविरहः कल्पयितुं न शक्यते इति नियमः वर्तते विनिगमनाविरहादेव खलु कालं वयं स्थापयामः तत्र कालस्य सिद्धिः तदेव खलु भवति यदा विनिगमनाविरहात् कालः सिद्ध्यति तस्मिन् काले पुनः विनिगमनाविरहः स्वीकर्तुं न शक्यते इति नियमात् तत्र स्वीकर्तुं न शक्यते इदानीं घटः अस्मिन् काले घटः अस्ति इत्यादि प्रतीतिः ज्ञानं सूर्यपरिस्पन्दनम् इत्युक्ते सूर्यस्य गतिरूपक्रिया वर्तते खलु तत् यद् विषयीकरोति तत् सूर्यपरिस्पन्दादिना क्रिया सह घटपटादिपदार्थानां किञ्चित् सम्बन्धः स्वीकार्यः इत्युक्ते सः संयोगः नास्ति यदा सूर्यक्रिया घटस्य किञ्चित् संयोगः वर्तते वा नास्ति न समवायः किमर्थं सूर्यक्रियायाः असमवायात् नापि स्वरूपः द्वयोः तदभावात् किन्तु तत्र सम्बन्धः किं वर्तते चेत् स्वाश्रय तपन संयोगी संयोगात्मकः परम्परासम्बन्धः तत्र वर्तते स्व इत्युक्ते सूर्यक्रिया स्वाश्रयः तपनः भवति तस्य संयोगे कालः भवति तत् संयोगः घटे वर्तते इति परस्परसम्बन्धघटकः कालः तत्र कल्प्यते तर्हि आकाशदिक् आत्मसु कल्प्यताम् इति चेत् तत्रापि कल्प्यते शक्यते विनिगमनाविरहात् इति उक्तमेव अत एव अतिरिक्तं द्रव्यं कालः इति सिद्ध्यति तस्य कालस्यैव सर्वपदार्थानाम् आश्रयत्वम् इत्युक्ते यतः कालः सर्वदा वर्तते सर्वमपि यद्यद् उत्पद्यते यद्यद् नश्यति सर्वमपि काले एव भवति कालं त्यक्त्वा किञ्चिदपि न भवति अतः एवं तत्र प्रमाणं दर्शयितुं प्रथमप्रमाणं जन्यानां जनकः कालः यतः जगताम् आश्रयः जगतां यद्यद् उत्पद्यते यद्यद् नश्यति यद्यद् स्थास्यति सर्वमपि काले एतत् पर्यन्तं तद्भवनः अयं मन्दिरं सहस्रवर्षकालीनः मन्दिरं सहस्रवर्षकालीनम् इति वदामः एवं वक्तुं शक्यते खलु तत्सर्वमपि जगताम् आश्रयः कालः वर्तते चेदेव वक्तुं शक्यते अतः जगति यावन्ति सन्ति सर्वमपि काले एव उत्पद्यते काले एव स्थास्यते काले एव नश्यते अतः तद् जगताम् आश्रयः कालः इति कालसिद्धिः एकप्रमाणेन तत्र विवरीकृतम् आसीत् परापरत्वधीहेतुः क्षणादिः स्यात् उपादितः परत्वापरत्व तदे द्वितीयं तत्र प्रमाणान्तरम् अन्यत् प्रमाणं दर्शयति तदा परापरत्व इति परापरत्वधीहेतुः इत्युक्तं परत्व अपरत्व बुद्धेः असाधारणं निमित्तकारणम् इत्युक्तुं शक्यते निमित्तं तत् कालः एव भवति परत्व अपरत्वयोः असमवायिकारणसंयोगाश्रयः लाघवात् अतिरिक्तः कल्प्यते इति तत्र भावः तदा परत्वापरत्वे
परत्वा परत्वे इत्युक्ते कालिकं परत्वं ज्येष्ठत्वम् इति उक्तं खलु तर्कसङ्ग्रहे। कालिक अपरत्वं कनिष्ठत्वम् इत्यपि उक्तं खलु। ज्येष्ठे अयं परः इति, कनिष्ठे अयम् अपरः इति अस्माभिः प्रतीतिः तत्र वर्तते एव। तत् प्रतीतेः असाधारणनिमित्तकारणं किं भवति? असाधारणनिमित्तकारणं कालः एव भवति इति तत्र व्याख्यातव्यः। कालत्वव्याप्य ज्येष्ठत्वादि धर्मावच्छिन्न कार्यता निरूपित कारणतावान् कालः भवति। कालिकपरत्वापरत्वे असमवायिकारणसंयोगजन्ये भावत्वे सति कार्यत्वात् घटवत् इति अनुमानं तत्र कर्तुं शक्यते। तदा कालिकपरत्वापरत्वे इति अस्माकं पक्षे वर्तते। असमवायिकारणसंयोगजन्ये भावत् असमवाये तत् साध्यं भवति। भावत्वे सति कार्यत्वात् घटवत् इति अनुमानम् अस्माभिः स्वीकर्तुं शक्यते। परत्वापरत्वे असमवायिकारणजन्ये असमवायिकारणेन उत्पद्येते। तयोः असमवायिकारणं तु कालः अथ च पिण्डः, तयोः संयोगः। तदा तत्संयोगस्य आश्रयः कालः। परत्वापरत्वसमवायिकारणसंयोग आश्रयते अपि कालस्य सिद्धिः भवति। कालः एकः अपि उपाधिभेदात् क्षणव्यवहारः इति उक्तं खलु। कालः एकोपि एका नास्ति, एकोपि उपाधिभेदात् क्षणादिव्यवहारविषयः इत्युक्तम्। उपाधिस्तु स्वजन्यविभागप्रागभाव अवच्छिन्नं कर्म पूर्वसंयोग अवच्छिन्न विभागः। पूर्वसंयोग नाश अवच्छिन्न उत्तरसंयोग प्रागभावः वा भवति। यदि क्षणविभागक्रमः उपाधिः इति पश्यामः चेत् स्वजन्य प्रथमं किं भवति? कर्म भवति चेत् स्वजन्य प्रागभावावच्छिन्नं कर्म भवति खलु। प्रथमं किं भवति? प्रथमं पूर्वसंयोग अवच्छिन्न विभागः वा उपाधिस्तु स्वजन्य विभाग प्रागभाव अवच्छिन्नं कर्म। स्वजन्य विभाग, स्वजन्यं भाग कर्म स्वजन्य कुत्रचित् वर्तते, ततः विभागं भवति, तदपि प्रागभाव अवच्छिन्नं कर्म। प्रागभावे यः वर्तते कर्म स्वजन्य प्रागभाव अवच्छिन्नं कर्म भवति। तदा पूर्वसंयोग अवच्छिन्न विभागः। यत्र पूर्वसंयोगः वर्तते तत्र पूर्वसंयोग अवच्छिन्न विभागः भवति। तत्र तृतीयं किं भवति? पूर्वसंयोग नाश अवच्छिन्न उत्तरसंयोग प्रागभावः। तत्र पूर्वसंयोगं नाशं भवति, तदनन्तरम् उत्तरसंयोग उत्तरे यद्वर्तते तेन संयोगः भवति, उत्तरसंयोगप्रभावः। तदा अनन्तरं किं भवति? उत्तरसंयोग अवच्छिन्नं कर्म। उत्तरसंयोग अवच्छिन्नं कर्म भवति। प्रथमं क्रिया, द्वितीयं विभागः, पूर्वदेशसंयोगनाशः, चतुर्थं भवति उत्तरदेशसंयोगः, पञ्चमः भवति क्रियानाशः। एतदेव खलु अस्माकं चिन्तितं पठितम् अस्ति। आचार्यैः उक्तमपि आसीत्। प्रथमं क्रिया भवति चेत् तत्र विभागः वर्तते, तद्विभागात् पूर्वदेशे यत् संयोगः वर्तते तस्य नाशः भवति, तदनन्तरम् उत्तरदेशे यद्भवति तेन संयोगः भवति, तदा क्रियानाशः इत्येव खलु अस्माकं क्षणविभागक्रमे उक्तं। तदेव अत्र दर्शितम् आसीत्। कालसिद्ध्यर्थं ग्रन्थकारेण यदि प्रमाणद्वयम् उक्तम् इत्युक्तम्, एकं परत्वापरत्वविहेतुः अस्माभिः दृष्टं, यतः यः ज्येष्ठः परः इति, कनिष्ठः अपरः इति वक्तुं शक्यते खलु। अतः एव खलु अस्माकं वर्षाण्यपि BC AC अपि वर्तते। तदनन्तरं तस्य पूर्वं, मरणात् पूर्वं, मरणात् अनन्तरम् एतत् सर्वमपि व्यवहारः परत्वापरत्वधिहेतुः तत्र सिद्ध्यति एव। यद्यपि तदा प्रमाणद्वय आश्रयत्वेन परत्वापरत्वबुद्ध्या च प्रमाणद्वयं दर्शितमेव आसीत्। यद्यपि परत्वापरत्वधिहेतु काले अपि वर्तते, दिशि अपि वर्तते, किन्तु कालनिरूपणे कालिकमेव भवति, दैशिकं न भवति। दिशि निरूपणे दैशिकमेव स्वीकर्तव्यं भवति। कालः इत्युक्ते कालः कलयतामहम् इति भगवान् भगवद्गीतायाम् उक्तः खलु। तत्र
कलनात् सर्वभूतानां सकालपरिकीर्तितः इत्यपि वर्तते। कलनात् इत्युक्ते अर्थात् किं भवति, समस्त उत्पन्नपदार्थानाम् आयुः अनेन परिगण्यते। एतत् पर्यन्तं वर्तते, एतद्दिने वर्तते, एतावन् मासा एतावन् वर्षाणि वर्तन्ते, एतत् सर्वमपि वक्तुं शक्यते। किम् आधारीकृत्य इत्युक्ते कालम् आधारीकृत्य एव भवति। अतः कलनात् सर्वभूतानां स कालः परिकीर्तितः। का इत्युक्ते अनेन जगति उत्पन्नसमस्तपदार्थानाम् आयुः परिगण्यते इति कारणात्। स कालस्तु कार्यं प्रति निमित्तकारणमेव अधिकरणमेव भवति। यदा कार्यत्वावच्छिन्नकालिकसम्बन्धावच्छिन्नकार्यता निरूपित तादात्म्यसम्बन्धावच्छिन्न अधिकरणता, तादृश अधिकरणतया निमित्तकारणत्वं कालत्वम् इति कालविषयलक्षणं वयं वक्तुं शक्नुमः एव। सः कालः कालिकसम्बन्धेन उत्पत्तेः अधिकरणत्वात् जन्यानां जनकः कालः इति उक्तं, यतः जगतः आधारः भवति इति अस्माभिः दृष्टमेव वर्तते। ननु एकस्य कालस्य सिद्धौ क्षणदिनमासवर्षादिसमयभेदः न स्यात्। अतः क्षणादिः स्यात् उपाधितः। कालः एकः इति वदति भवान्, किन्तु यदि ह्यः, इदानीं, श्वः, पूर्वमासे, आगामिवर्षे इत्यादिकं कथं भवति? ननु एकस्य कालस्य सिद्धौ भवतां कालस्य सिद्धिः आसीत् अङ्गीकुर्मः। कालः एकः सिद्धः। क्षणदिनमास वर्ष पक्ष एतादि भेदं कुत्र वर्तन्ते? शताब्दी एतत् सर्वं वदामः खलु, कुत्र वर्तन्ते एतत् सर्वम् इत्युक्ते क्षणादिः स्यात् उपाधितः। उपाधिस्तु किं भवति? चतुर्विधाः क्षणस्य उपाधयः भवन्ति। प्रथमक्षण उपाधिः किं भवति? एतत् अस्माभिः प्रथमं दृष्टमेव। स्वजन्यविभागप्रागभाव अवच्छिन्नकर्म। स्वजन्य इत्युक्ते मूर्तद्रव्यनिष्ठक्रिया भवति, तस्याः विभागः द्वितीयक्षणे भवति, तदा तस्याः प्रागभावः तत्र वर्तते, तदेव स्वजन्यविभागप्रागभावविशिष्टक्रिया इति तस्य कालस्य प्रथमक्षणः वर्तते। द्वितीयक्षण उपाधिः किं भवति? पूर्वसंयोग अवच्छिन्न विभागः। पूर्वदेशे मूर्तद्रव्यनिष्ठक्रियायाः यत् संयोगमासीत् तस्य विभागः भवति स्वजन्यविभागनाश पूर्वसंयोगविशिष्ट स्वजन्यविभागः इति भवति। तृतीयक्षण उपाधिः किं भवति? पूर्वसंयोगनाश अवच्छिन्न उत्तरसंयोगप्रागभावः। यदा पूर्वसंयोगनाशः अवच्छिन्नं भवति तदा उत्तरसंयोगे तत्र प्रागभावः वर्तते खलु। उत्तरदेशे इदानीम् प्रागभावः एव वर्तते। यत् पूर्वसंयोगनाशविशिष्टक्रिया अग्रिमक्षणे उत्तरदेशेन संयुज्यते, उत्तरदेशक्रिया संयुज्यते। अतः इदानीम् उत्तरदेशसंयोगस्य प्रागभावः वर्तते एव खलु। तदेव उक्तं पूर्वसंयोगनाशविशिष्ट उत्तरसंयोगप्रागभावः इति। चतुर्दक्षिण उपाधिः उत्तरदेशे संयोगं भवति, उत्तरदेशसंयोग अवच्छिन्नकर्म भवति। उत्तरदेशवर्ते संयोगविशिष्टा भवति क्रिया, उत्तरदेशसंयोगावच्छिन्न क्रियोपलक्षितकालः चतुर्दक्षिण उपाधिः भवति। चतुर्दक्षिणे क्रियायाः नाशः प्रारम्भः भवति इति कारणात् पञ्चमक्षणे इति किञ्चिदपि नोक्तं। यद्यपि अस्माकं वयं वदामः तदनन्तरं क्रियानाशः इत्युक्ते पञ्चमक्षणः इति स्वीकर्तुं शक्यते इति वयं वदामः, किन्तु चतुर्दक्षिणे एव क्रियायाः नाशः तत्र आरम्भः भवति। अतः पञ्चमक्षणः तत्र न उक्तः, चतुर्दक्षिणपर्यन्तमेव तत्र उच्यते। एवं कर्मान्तरस्य तदेव उक्तम्, उपाधिस्तु स्वजन्यविभागप्रागभाव अवच्छिन्नं कर्म। द्वितीयं भवति पूर्वसंयोग अवच्छिन्न विभागकर्म। तृतीयं भवति पूर्वसंयोगनाश अवच्छिन्न उत्तरसंयोगप्रागभाव। चतुर्दक्षिणे भवति उत्तरसंयोग अवच्छिन्नं कर्म। न च उत्तरसंयोगानन्तरं क्षणव्यवहारः न स्यात्। अतः तदनन्तरं क्षणः नास्ति वा, चतुर्दक्षिणाः एव सन्ति वा इति न उक्तं। कर्मान्तरसत्वात् अन्यकर्म अन्यस्मिन् कर्मणि भवति खलु, कर्म अन्तरं तत्र वर्तते खलु। महाप्रलये क्षणादिव्यवहारः यद्यस्ति तदा ध्वंसेन उपपादनीयः, दिनादिव्यवहारस्तु तत्क्षणकूटैः एव
इत्युक्ते तदा एतत् क्षणकूटमेव पुनरावृत्तिगणनया दिनः मासः संवत्सरः इत्यादि नाम्ना भवति। तदनन्तरमपि कालः वर्तते, चतुर्दक्षणपर्यन्तम् अस्माभिः यद् लिखितं तदेव चतुर्दक्षणं पुनः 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 आवर्तनं भवति। एतत् क्षणकूटं पुनः आवृत्तिगणनया एतत् क्षणकूटं चतुर्थपर्यन्तं कितना वर्तते, तदनन्तरम् एतावत् घण्टापर्यन्तम् एकदिनं, तदनन्तरम् एतावत् दिनपर्यन्तं मासः, एतावत् वर्षपर्यन्तं मासपर्यन्तं वर्षः इत्यादि भेदः दिनः मासः संवत्सरः इत्यादि नाम्ना अस्माभिः व्यवह्रियते। तदा सति महाप्रलयलक्षणस्य अव्याप्तिः खलु। यतः महाप्रलये समस्तभावकार्याणां विनाशे क्रियापि नश्यति, तत्र क्रियापि नश्यति खलु, समस्तभावकार्याणां नाशः सम्भवति, तत्र क्रियापि तदनन्तरं किञ्चित् न भवति। उत्तरसंयोगः तत्र प्रागभावः वर्तते वा पुनः कर्तते वर्तते, तत्र संयोगः वर्तते, तदा क्षणोपाधिः तत्र कथं वर्णयितुं शक्यते महाप्रलयादिषु इत्युक्ते महाप्रलयक्षणः तु अप्रसिद्धः। अत एव उक्तं स्ववृत्तिध्वंसप्रतियोगी, प्रतियोगिक यावद्ध्वंस एव उपाधिः। तद्विशिष्टमहाप्रलयः एव क्षणव्यवहारविषयः भवति, ध्वंसेन एव तत्र उत्पादनीयः इत्युक्ते प्रतियोगिकध्वंसः, स्ववृत्तिध्वंसप्रतियोगी प्रतियोगिकध्वंस एव उपाधिः इति स्वीकर्तव्यं। तद्विशिष्टमहाप्रलयः एव क्षणव्यवहारविषयः तत्र भवति। अत एव उक्तं क्षणादिव्यवहारः यज्जस्ति ध्वंसेन एव उपादेयः। दिनादिव्यवहारस्तु तत् क्षणकूटैरेव। दिनादिः कथं सम्पद्यते इत्युक्ते तत् क्षणकूटम् एतावत्पर्यन्तं चतुर्दक्षणपर्यन्तम् अस्माभिः उक्तं। चतुर्दक्षणपर्यन्तं घण्टा कथं भवति, घण्टानन्तरं कदा दिनं भवति, दिनानन्तरं कदा मासः भवति इति सर्वमपि अस्माभिः द्रष्टव्यम् अस्ति। एवं कालविभागः आसीत्। धन्यवादाः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। श्रीगुरुभ्यो नमो नमः।